श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 32 सर्गः। ततः शूर्पणखा दृष्ट्वा सहस्राणि 14 हतान्येकेन रामेण रक्षसां भीमकर्मणाम्। दूषणं च खरं चैव हतं त्रिशिरसा सह दृष्ट्वा पुनर्महानादं ननादजलदो यथा। सा दृष्ट्वा कर्म रामस्य कृतमन्यैः सुदुष्करं जगाम परमोद्विग्ना लङ्कां रावणपालिताम्। सा ददर्श विमानाग्रे रावणं दीप्ततेजसम् उपोपविष्टं सचिवैः मरुद्भिरिव वासवम्। आसीनं सूर्यसङ्काशे काञ्चने परमासने रुक्मवेदिगतं प्राज्यं ज्वलन्तमिव पावकम्। देवगन्धर्वभूतानां ऋषीणां च महात्मनाम् अजेयं समरे शूरं व्यात्ताननमिवान्तकम्। देवासुरविमर्देषु वज्राशनिकृतव्रणम् ऐरावतविषाणाग्रैः उद्घृष्टकिणवक्षसम्। विंशद्भुजं दशग्रीवं दर्शनीयपरिच्छदं विशालवक्षसं वीरं राजलक्षणशोभितम्। स्निग्धवैडूर्यसङ्काशं तप्तकाञ्चनकुण्डलं सुभुजं शुक्लदशनं महास्यं पर्वतोपमं विष्णुचक्रनिपातैश्च शतशो देवसंयुगे अन्यैः शस्त्रप्रहारैश्च महायुद्धेषु ताडितम्। आहताङ्गं समस्तैश्च देवप्रहरणैस्तथा अक्षोभ्याणां समुद्राणां क्षोभणं क्षिप्रकारिणम्। क्षेप्तारं पर्वतेन्द्राणां सुराणां च प्रमर्दनम् उच्छेत्तारं च धर्माणां परदाराभिमर्शनम्। सर्वदिव्यास्त्रयोक्तारं यज्ञविघ्नकरं सदा पुरीं भोगवतीं प्राप्य पराजित्य च वासुकिम्। तक्षकस्य प्रियां भार्यां पराजित्य जहारयः कैलासपर्वतं गत्वा विजित्य नरवाहनम्। विमानं पुष्पकं तस्य कामगं वै जहारयः वनं चैत्ररथं दिव्यं नलिनीं नन्दनं वनम्। विनाशयति यः क्रोधात् देवोद्यानानि वीर्यवान् चन्द्रसूर्यौ महाभागौ उत्तिष्ठन्तौ परन्तपौ निवारयति बाहुभ्यां यः शैलशिखरोपमः। 10 वर्षसहस्राणि तपस्तप्त्वा महावने पुरा स्वयंभुवे धीरः शिरांस्युपजहारयः।
देवदानवगन्धर्वपिशाचपतगोरगैः अभयं यस्य सङ्ग्रामे मृत्युतो मानुषादृते मन्त्रैरभिष्टुतं पुण्यम् अध्वरेषु द्विजातिभिः हविर्दानेषु यः सोमम् उपहन्ति महाबलः प्राप्तयज्ञहरं क्रूरं ब्रह्मघ्नं दुष्टचारिणं कर्कशं निरनुक्रोशं प्रजानाम् अहिते रतम् रावणं सर्वभूतानां सर्वलोकभयावहं राक्षसी भ्रातरं शूरं साददर्श महाबलम् तं दिव्यवस्त्राभरणं दिव्यमाल्योपशोभितम् आसने सुपविष्टं च कालकालमिवोद्यतम् राक्षसेन्द्रं महाभागं पौलस्त्यकुलनन्दनं रावणं शत्रुहन्तारं मन्त्रिभिः परिवारितम् अभिगम्याब्रवीद्वाक्यं राक्षसी भयविह्वला तमब्रवीद्दीप्तविशाललोचनं प्रदर्शयित्वा भयमोहमूर्च्छिता सुदारुणं वाक्यमभीतचारिणी महात्मना शूर्पणखा विरूपिता इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 32 सर्गः।